ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇವತ್ತು ಚಂದ್ರದರ್ಶನ. ಈ ಚಂದ್ರದರ್ಶನದ ವಿಶೇಷತೆ ಅಂದರೆ ಇವತ್ತು ಚಂದ್ರದೇವರ ಪ್ರೀತಿಯ ಪತ್ನಿಯಾದ ರೋಹಿಣಿ ನಕ್ಷತ್ರ ಬಂದಿದೆ ಹಾಗೂ ಇವತ್ತು ಧೃತಿಯೋಗವೂ ಬಂದಿದೆ. ಈ ಶಕ್ತಿಶಾಲಿ ಚಂದ್ರದರ್ಶನದ ದಿನ ನಾವು ಒಂದು ಶಕ್ತಿಶಾಲಿ ಚಂದ್ರ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ ಹಾಗೂ ಸಂಜೆ ತಲಾ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ಮನಸ್ಸಿನ ಕಿರಿಕಿರಿ ದೂರವಾಗಿ ಮಾನಸಿಕ ಶಾಂತಿ ಲಭಿಸುತ್ತದೆ, ಆರೋಗ್ಯ ಭಾಗ್ಯ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ, ಎಲ್ಲ ರೀತಿಯ ಸಾಂಸಾರಿಕ ಭಯ ದೂರವಾಗ್ತದೆ, ಮನದಾಸೆಗಳು ಈಡೇರ್ತವೆ, ಸುಖ ಸಮೃದ್ಧಿ ದೊರೆಯುತ್ತದೆ ಮತ್ತು ಕಾರ್ಯಸಿದ್ಧಿಯಾಗುತ್ತದೆ. ಕಾರ್ಯಸಿದ್ಧಿಯ ಬಗ್ಗೆ ಈ ಮಂತ್ರದಲ್ಲಿ "ಕಾರ್ಯಸಿದ್ಧಿರ್ ಭವಿಷ್ಯತಿ" ಎಂದು ಹೇಳಿದ್ದಾರೆ. ಅಂದ್ರೆ ಈ ಮಂತ್ರವನ್ನು ಕೇಳುದ್ರಿಂದ ಭವಿಷ್ಯದಲ್ಲೂ ಮಾಡುವ ಎಲ್ಲ ಕೆಲಸದಲ್ಲಿ ಕಾರ್ಯಸಿದ್ಧಿಯಾಗ್ತದೆ ಅಂತ ಅರ್ಥ. ಧೃತಿಯೋಗದಿಂದ ಜೀವನದಲ್ಲಿ ಅಭಿವೃದ್ಧಿಯಾಗ್ತದೆ ಹಾಗೂ ಸರಿಯಾಗಿ ಯೋಚನೆ ಮಾಡಿ ಕೆಲಸ ಮಾಡುವ ಯೋಗ್ಯತೆ ಬರ್ತದೆ. ಇವತ್ತು ಚಂದ್ರಾಸ್ತವಾಗುವುದು ರಾತ್ರಿ 8:15ಕ್ಕೆ. ಹಾಗಾಗಿ 6:30ರಿಂದ 8 ಗಂಟೆಯ ಮಧ್ಯದ ಸಮಯದಲ್ಲಿ ಚಂದ್ರದೇವರನ್ನು ನೋಡ್ತಾ ಚಂದ್ರದೇವರಿಗೆ ಜಲಾರ್ಪಣೆ ಮಾಡಿ. ಜಲಕ್ಕೆ ಗಂಧ, ಅರಶಿನ, ಕುಂಕುಮ ಹಾಗೂ ಅಕ್ಷತೆಯನ್ನು ಮಿಶ್ರಣ ಮಾಡಿ ಇರಬೇಕು. ಜಲಾರ್ಪಣೆ ಮಾಡುವಾಗ "ಓಂ ಶ್ರೀ ಚಂದ್ರದೇವಾಯ ನಮಃ" ಅನ್ನುವ ಮಂತ್ರವನ್ನು ಹೇಳಿ. ಜಲಾರ್ಪಣೆ ಮಾಡಿದ ನಂತರ ಚಂದ್ರದೇವರಿಗೆ ಬಿಳಿ ಬಣ್ಣದ ಹೂವನ್ನು ಅರ್ಪಿಸಿ ಮತ್ತು ಪ್ರಾರ್ಥನೆ ಮಾಡಿ. ಶಿವದೇವರ ಮುಡಿಯಲ್ಲಿರುವ ಚಂದ್ರದೇವರಿಗೆ ಹೂವನ್ನು ಅರ್ಪಿಸಬಹುದು ಹಾಗೂ ಪ್ರಾರ್ಥನೆ ಮಾಡಿ. ಶಿವದೇವರ ಮುಡಿಯಲ್ಲಿರುವ ಚಂದ್ರದೇವರಿಗೆ ಹೂವನ್ನು ಇಡುವ ಮೊದಲು ಚಂದ್ರದೇವರಿಗೆ ಗಂಧ, ಅರಶಿನ, ಕುಂಕುಮವನ್ನು ಹಚ್ಚಿ ಆಮೇಲೆ ಪ್ರಾರ್ಥನೆ ಮಾಡಿ. ಪ್ರಾರ್ಥನೆ ಮಾಡಿದ ನಂತರ ಅಕ್ಷತೆಯನ್ನು ಅರ್ಪಿಸಿ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು. ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಮುಂದುವರ್ಸಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಚಂದ್ರದೇವರು ಎಷ್ಟು ಬಾರಿ ಜನ್ಮವನ್ನು ಪಡೆದುಕೊಂಡಿದ್ದಾರೆ? ಎ 1, ಬಿ 2, ಸಿ 3, ಡಿ 4. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಚಂದ್ರದರ್ಶನ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ "ಓಂ ಶ್ರೀ ಚಂದ್ರದೇವಾಯ ನಮಃ" ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। क्षीरोद्भवाय देवाय नमः शङ्करशेखरः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति।